देवास्थानि धर्माणि प्रथमान्या शन्नाते हनाकं महिमानः सजन्त यत्र पूर्वे शाद्याः शान्तिदेवाः हरि ओम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् हरि ओम् कात्यायन्ये च विद्महे कन्याकुमारी च धीमहि तन्नो गौरी प्रचोदयात् नानासुगन्धि पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्त गृहाण परमेश्वर शांगाय सपरिवाराय सयुधाय सशक्तिकाय सवाहनाय भगवते सामसदाशिवाय श्री वैद्यनाथेश्वर महादेवाय नमो नमः चरणकमलेषु मंत्रपुष्पाञ्जलि समर्पयामि कर्पूरनीराजनम् आराधिक्यं समर्पयामि भगवते वैद्यनाथेश्वर महादेवाय नमो नमः कर्पूरनीराजनम् आराधिक्यं समर्पयामि।